देशे मदीये प्रिय भारते च उपाश्रिता ये चरणां गुरूणां मुक्ताश्च मायारहिता सदा ते मुक्ताश्च मायारहिता सदा ते भवन्ति जीवाः सुखिनः सदैव ज्ञानं गुरूणां खलु मोक्षदं च फलानि सर्वाणि ददाति यत्तत् अज्ञानरोगस्य च भेषजं तत् गुरुं विना नास्ति गतिः नराणां गुरुं विना नास्ति गतिः नराणां शिक्षा विभिन्ना गुरवश्च भिन्नाः अनेकरूपाणि च शिक्षकानां कार्येषु रूपेषु विभिन्नज्ञानं तथैव बुद्धिः खलु ज्ञानरूपम् अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। नमः पार्वतीपतये।